घण्टासूलहलानि शङ्खमुषदे चक्रं धनुः सहायकम् हस्ताब्जैर्दधतीर्धरान्तविलसत् शीतांशुतुल्यप्रभाम् गौरी देहसमुद्भवा प्रियगता बाधारभूतां महा पूर्वाभद्र सरस्वतीमनुभजे शुम्भादिदैत्यार्दिनीम् ॐ क्लीं ऋषुर्वाज पुराशुम्भनिशम्भाभ्यामसराभ्यां सजीपतेः त्रैलोक्यं यज्ञभागाचरदावतवनाश्रयात् तवे विशूरितां तद्बोधनिकारं तदैतवां कौबेयमतयां यज्जचक्रादेवरुणस्य च तावे ओमार्जुनितचक्रोरमनिकर्मजातोरेवार्जुनाराजिता शताधिकाराश्रितसहस्राभ्यां सर्वे निराकृता महासुराभ्यां तां देवीं संस्मरन्ते पराजितां तयास्माकं वरो दत्तो यथा पत्सुस्मृता किल भवतां नाशयिष्यामि तत्क्षणात् परमापदः त्रिकृत्वापतिं देवा हिमवत्पन्नगेश्वर जन्मस्तत्कृतो देवी विश्वमायां प्रदष्टुः देवाऊरुः नमो देव्यै महादेव्यै शिवायै सततं नमः नमः प्रदत्ते भद्रायै नेहा प्रणता सदा रौद्रायै नमो नित्यायै गौरी धात्रै नमो नमः ज्योत्स्नायै चन्द्ररूपिण्यै सुभायै सततं नमः अल्यायै प्रदामृत्यै सिद्धये नमो नमः नैऋत्ये भूतां लक्ष्मी सर्वाण्यै नमो नमः दुर्गायै दुर्गायै सहायै सर्वकारिण्यै ध्यायै कृष्णायै रुद्रायै सततं नमः अतिसौम्यायै रौद्रायै निवासस्यै नमो नमः नमो जगत्प्रतिष्ठायै देवी कृत्यै नमो नमः या देवी सर्वभूतेषु विश्वमायै संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु भेदने कृत्यै नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु भेदरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु निद्रारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु क्षुधारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु ज्ञानारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु क्षान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु जातिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लज्जारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शान्तरूपेण संस्थिता नमस्तस्यै नमस्तस्यै नमः